ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिर्हर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते आत्मनेपदप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र एकविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् एकविंशे पाठे सर्वादौ वयं विगतपाठे आरब्धस्य मिथ्योपपदात् क्रियोऽभ्यासे इति सूत्रस्य दलकृत्यं दृष्टवन्तः। तत्र पृष्टं मिथ्योपपदात् किम् इति चेत् पदं सुष्ठु कारयति, अत्र मिथ्या इति उपपदं नास्ति इति कृत्वा आत्मनेपदमपि न भवति इति। तस्य अर्थः मूले स्वयमेव उक्तः ग्रन्थकर्त्रा, अभ्यासे नैव सत्यं पदं सुष्ठु कारयति प्रत्युदाहरणम् उक्त्वा प्रत्युदाहरणान्तरम् उपस्थापितम्। अभ्यासे किं सकृतपदं मिथ्या कारयति, अत्र मिथ्या इति उपपदम् अस्ति परन्तु अभ्यासविषयः गम्यमानः नास्ति। नाम असकृत्वम् अत्र नास्ति, सकृत्वम् एव प्रकृते वर्तते। नाम एकवारमेव मिथ्या कारयति इति तत्र पठितं। ततः पूर्वं भ्वादिप्रकरणे पठितमपि आत्मनेपदविधायकं सूत्रं स्वरितञ्यतः कर्तृविवराये क्रियाफले तदत्र स्मारितम्। अस्य यजते सुनुते इति एकमेकम् उदाहरणमपि प्रदत्तं, प्रत्युदाहरणमपि तत्र प्रदत्तं। कर्तृविवराये किं ऋत्विजो यजन्ति, कर्तृगामि क्रियाफलं यदि न भवति तदा ऋत्विजः यजन्ति सुन्वन्ति एवं परस्मैपदक्रियापदानि एव भवन्ति इति। प्रकृते इतः अग्रिमेषु सूत्रेषु कर्तृविप्राये इत्येतस्य अनुवर्तनं भवति इति कृत्वा इदं सूत्रमत्र उपन्यस्तं, नाम पुनः स्मारितं विशेषेण। ततः अपाद्वदः इति सूत्रं वयं पठितवन्तः। अप इति उपसर्गात् परतः वद इति धातोः आत्मनेपदं भवति इति सूत्रस्य अर्थः दृष्टः। अपवदते इति उदाहरणं दृष्टं। तत्र उक्तं कर्तृविप्राये इत्येव, अतः परगामी क्रियाफलं यदि तदा तु परस्मैपदमेव, अतः तत्र मूले उक्तम् अपवदति इति। तदनन्तरं पूर्वं पठितं णिचश्च इति सूत्रमपि स्मारितं। कारयते इति तस्य उदाहरणं दृष्टं। कर्तृभिप्राये आत्मनेपदं, अकर्तृभिप्राये तु परस्मैपदं भवति इति तत्र दृष्टं। ततः अग्रे सूत्रमस्माभिः पठितं समुदाङ्भ्यो यमो ग्रन्थे इति। तत्र अग्रन्थे अर्थे सम् उत् आङ् एतेभ्यः परतः यम् इति धातोः आत्मनेपदं भवति इति सूत्रस्य अर्थो दृष्टः। ततः व्रीहीन् संयच्छते इति समुपसर्गपूर्वकस्य उदाहरणं। ततः भारम् उद्यच्छते इति उदु उपसर्गात् परतः यमः उदाहरणं। वस्त्रम् आयच्छते इति आङः परतः यमः आत्मनेपदस्य च उदाहरणं दृष्टं। क्रमशः उदाहरणत्रयमपि इदम् अस्माभिः दृष्टं। ततः अग्रन्थे किम् इति पृष्टम्। उद्यच्छति वेदम् अधिगन्तुम् उद्यमं करोति इत्यर्थः। कर्तृभिप्राये इत्येव व्रीहीन् संयच्छति इति तत्र प्रत्युदाहरणमपि दृष्टं। ततः अग्रिमं सूत्रम् अस्माभिः पठितम् अनुपसर्गाज्ञः इति। ज्ञाधातोः उपसर्गरहितादेव आत्मनेपदं भवति। गान् जानीते
इति तत्र उदाहरणं दृष्टं। प्रत्युदाहरणं तु स्वर्गं लोकं न प्रजानाति। स्वर्गं लोकं नाम स्वर्गलोकः यः वर्तते तं लोकं न प्रजानाति इति पठितं। तत्र भट्टिकाव्यस्य उपसर्गपूर्वकस्य ज्ञाधातोः आत्मनेपदप्रत्ययविधानस्य लिटि साधुत्वम् अत्र ग्रन्थकारेण प्रतिपादितं। तत्रोक्तं कथं तर्हि भट्टिः इत्थन्नृपः पूर्वम् अवालुलोचे ततः अनुजज्ञे गमनं सुतस्य इति चेत् तत्र उक्तं भोः अयं कर्तरि लकारः नास्ति, अयं कर्मणि लकारः वर्तते इति। तत्र नृपेण इति विपरिणामं कृत्वा नाम नृपः इति प्रथमान्तं यत् पदं सूत्रे वाक्ये दृश्यते, काव्ये दृश्यते, तस्य तृतीयान्ततया विपरिणामं कृत्वा अनुजज्ञे इत्यत्र अन्वयेन तत्र कर्मणि लिटि प्रथमपुरुषस्य एकवचने अयं प्रयोगः युज्यते इति तत्र उक्तम्। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। कथमिति अनुपूर्वकस्य अनुमत्यर्थकस्य ज्ञाधातोः उपसर्गपूर्वकतया प्रकृतसूत्रस्य अप्रवृत्तेः सकर्मकतया कर्मकाच्च इत्यस्य अप्रवृत्तेः अनुजज्ञे इति कथम् आत्मनेपदमित्यर्थः समाधत्ते कर्मणि लिडिति तथा च भावकर्मणोः इति आत्मनेपदमिति भावः सुतस्य गमनम् अनुज्ञातमित्यर्थः फलति। नन्वेवं सति नृप इति प्रथमान्तस्य कथम् इह अन्वयः इत्यत आह नृपेणेति विपरिणाम इति अवालुलोचे इत्यत्र अन्वितं नृप इति प्रथमान्तं तृतीयया विपरिणमितम् अत्र अनुषज्यते इत्यर्थः। विपरिणमितम् इति भवेत् वा विपरिणमितं कदाचित् ण्यन्तात् प्रयोगः कृतः स्यात् वा इति। अस्तु, अनुषज्यते नाम तस्य अत्र अनुषङ्गो भवति इति एतावत्पर्यन्तं वयम् अत्र व्याख्याभागं पठितवन्तः। एतावांश्च विशेषः आहत्य गते पाठे प्रवृत्तः। अयम् अस्माकं क्रमे तिङन्ते आत्मनेपदप्रकरणस्य 21तमः पाठः प्रवृत्तः अभूत्। अधुना तिङन्ते आत्मनेपदप्रकरणस्य अस्माकं क्रमे 22तमः पाठः अन्तिमश्च पाठः आरब्धो भवति। तत्र प्रकरणस्यास्य अन्तिमं सूत्रं पठनीयं वर्तते। यद्यपि णेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने इति सूत्रपठनवेलायां व्याख्यायाम् इदं सूत्रम् अस्माभिः सामान्येन पठितं। तत्रापि अस्य सूत्रार्थः ज्ञातः आसीत् आवश्यकतानुरोधेन। तथापि ग्रन्थक्रमानुरोधेन अष्टाध्यायीक्रमानुरोधेन च इदं सूत्रम् अधुना अस्मत्पुरतः उपस्थितम् इति कृत्वा पठामः। विभाषोपपदेन प्रतीयमाने व्याख्यात्रापि अत्र इङ्गितं क्रियमाणमस्ति। विभाषोपपदेन सूत्रे विभाषा इति एकं पदं भवति प्रथमं, द्वितीयम् उपपदेन, तृतीयं प्रतीयमाने इति च पदं भवति। व्याख्याता कथयति स्वरितङीत इत्यादीति। मूले उक्तं खलु स्वरितङितः इत्यादि पञ्चसूत्र्या यदात्मनेपदं विहितं तत् समीपोच्चारितेन पदेन, उपपदं नाम समीपोच्चारितेन पदेन, तद् उदाहरणेषु स्फुटीभविष्यति। क्रियाफलस्य कर्तृगामित्वे द्योतिते वा स्यात् नाम आत्मनेपदमत्र कर्तृगामित्वे
विकल्पेन विधीयते। नाम पक्षे क्रियाफलस्य कर्तृगामित्वे सत्यपि क्रियाफलस्य कर्तृगामित्वे परस्मैपदम् अपि भवति, परन्तु पञ्चसूत्र्या यदा आत्मनेपदं विधीयते तदात्मनेपदमेव अत्र विकल्प्यते, एवं खलु। कर्तृभिप्राये क्रियाफलेति स्वरितञ्यतः इत्यादि सूत्रतः अनुवर्तते। अनुदात्तं यदा आत्मनेपदमित्यतः आत्मनेपदमिति चापि अनुवर्तते। व्याख्याता कथयति, परिगणयति, परिगणनं कारयन्नस्ति पञ्चसूत्र्याः। किं? स्वरितञ्यतः कर्तृभिप्राये क्रियाफले अपाद्वतः च समुदाङ्भ्यो यमो ग्रन्थे अनुपसर्गाज्ञः इति पञ्चसूत्री इत्यर्थः। तर्हि पश्यन्तु, स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इत्यनेनापि यदात्मनेपदं विहितं तत्र कर्तृभिप्राये क्रियाफले गम्यमाने अस्माभिः परस्मैपदप्रयोगोऽपि कर्तुं शक्यते। सः विकल्पेन तत्र भवति आत्मनेपदविधानं। तत्तदात्मनेपदविधानं तत्र प्रकृतसूत्रेण विकल्प्यते इति भावः। व्याख्याता कथयति, समीपोच्चारितं पदम् उपपदं न तु तत्रोपपदं सप्तमीस्थम् इति सङ्केतितं। तत्रोपपदं सप्तमीस्थम् इत्यत्र उक्तम् उपपदम् अत्र न भवति। समीपम् उच्चारितं पदम् उपपदं भवति। कुतः? असम्भवात्। तदाह नाम असम्भवः कुतः? यतः समासप्रसङ्गः नास्ति खलु, उपपदसमासः खलु अपेक्षितः। ततः अपि च धातोः अधिकारे तत्र उक्तं खलु, तत्रोपपदं सप्तमीस्थम् अस्मिन् धातोः अधिकारे। अत्र तु धातोः अधिकारे अयं विषयः आत्मनेपदविधानविषयः न खलु उच्यमानः अस्ति। अग्रे कथयति, तदाह समीपोच्चारितेन पदेन इति सूत्रार्थः पठितः एव अस्माभिः। अग्रे कथयति, फलस्य कर्तृगामित्वे नित्यम् आत्मनेपदे पञ्चसूत्र्या प्राप्ते विभाषेयम् इति विभाषा इयमिति नवेति विभाषासूत्रे इति भाष्ये स्पष्टं। नाम प्राप्तविभाषा एषा भवति इति भावः। उदाह्रियन्ते अग्रे, स्वं यज्ञं यजति यजते वा। व्याख्याता कथयति, स्वीयम् इत्यर्थः। कथयति, अत्र स्वशब्देन एव फलस्य आत्मगामित्व अवगमात् स्वरितञ्यतः कर्तृभिप्राये क्रियाफले नित्यं नित्यात्मनेपदस्य अनेन विकल्पः, एवं खलु। अग्रे मूले पश्यामश्चेत् व्याख्याता तु कारयति इत्यत्र कथयन्नस्ति। मूले इतोपि उदाहरणमस्ति, स्वं कटं करोति कुरुते वा। अत्रापि स्वरितञ्यतः कर्तृभिप्राये क्रियाफले इत्यनेन ञत्वात् आत्मनेपदं नाम कर्तृगामिनि क्रियाफले नित्यं कर्तृगामिनि क्रियाफले आत्मनेपदमेव प्राप्यमाणमासीत्, एतेन सूत्रेण विकल्प्यते। कर्तृगामिनि क्रियाफले अत्र परस्मैपदमपि पक्षे भवति। स्वं कटं करोति कुरुते वा। सम्यक्। ततः स्वं पुत्रम् अपवदति अपवदते वा इत्यस्ति खलु। अत्र अपादवदः इत्यनेन कर्तृगामिनि क्रियाफले आत्मनेपदमेव प्राप्तं, परन्तु विभाषोपपदेन प्रतीयमाने इत्यनेन विकल्पितम्। अतः कर्तृगामिनि क्रियाफले परस्मैपदमपि भवति। स्वं पुत्रम् अपवदति इत्यपि भवति। अग्रिमम् उदाहरणं व्याख्याता उपस्थापयन्नस्ति। मूले उक्तं खलु, स्वं यज्ञं कारयति कारयते वा। कथयति, स्वं यज्ञं कारयति इत्यत्र णिचश्च इत्यस्य अनेन विकल्पः। णिचश्च इत्यनेन कर्तृगामिनि क्रियाफले आत्मनेपदं प्राप्तं, परन्तु कर्तृगामिनि क्रियाफले आत्मनेपदस्य विकल्पः अत्र कृतः। अतः स्वं यज्ञं कारयति इति अपि प्रयोगः भवति। अग्रे कथयति व्याख्याता, स्वं व्रीहिमिति। मूले पश्यामः, स्वं व्रीहिं संयच्छति संयच्छते वा। कथयति, अत्र समुदाङ्भ्यो यमो ग्रन्थे इत्यनेन विकल्पः। अत्रापि तथैव कर्तृगामिनि क्रियाफले
प्रत्ययः प्राप्तः परन्तु प्रकृतसूत्रेण विकल्पितः। स्वाङ्गान् जानाति जानीते वा व्याख्याता कथयति अत्र अनुसर्गाज्ञः इत्यनेन विकल्पः प्राप्तः। नाम कर्तृगामिनि क्रियाफले एव विकल्पः, कर्तृगामिनि क्रियाफले अत्र आत्मनेपदम् एव विहितम् आसीत्, परन्तु कर्तृगामिनि क्रियाफले अत्र तस्य आत्मनेपदस्य विकल्पः कृतः, अतः पक्षे परस्मैपदप्रत्ययोऽपि लब्धः इति भावः। एवं खलु अग्रे कथयति व्याख्याता इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदी व्याख्यायां बालमनोरमाख्यायाम् आत्मनेपदव्यवस्था समाप्ता। आत्मनेपदव्यवस्था समाप्ता। अपि च अस्मिन् सूत्रे इमानि यजते, यजति यजते, करोति कुरुते, अपवदति अपवदते, कारयति कारयते, संयच्छति संयच्छते, जानाति जानीते इत्यादीनि सर्वाणि अपि उदाहरणानि सर्वेषु अपि लकारेषु पूर्वं सूक्तानि सम्यक्तया च साधितानि वर्तन्ते, अतः पुनः वक्तव्यानि इति नास्ति। मूले कथयति इति तिङन्ते आत्मनेपदप्रकरणं। तर्हि मित्राणि अत्र अधुना आत्मनेपदप्रकरणस्यापि सम्पन्नता अभूत्। लघीयान् पाठः अस्माकम् एषः अद्य प्रवृत्तः। अग्रिमे पाठे वयम् अग्रिमं परस्मैपदप्रकरणम् आदाय उपस्थिताः भविष्यामः। अद्यतनपाठः अद्यतनप्रकरणं च अत्रैव उपसंह्रियते। अयं 22 अन्तिमः च पाठः अस्य प्रकरणस्य सम्पन्नः। मङ्गलं। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्तिमं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च सर्वेभ्यः भवद्भ्यः नमो नमः।